ॐ श्री महागणाधिपतये नमः ॐ श्री महासरस्वत्यै नमः श्रीललिताष्टोत्तरसतनामावळि ॐ निरजिताचलशृङ्गाग्रमध्यस्थायै नमः ॐ हिमाचलमहावंशपावनायै नमः ॐ शङ्करार्धाङ्गसौन्दर्यशरीराय नमः ॐ लसन्मरकतस्वच्छविग्रहायै नमः ॐ महातिशयसौन्दर्यलावण्यायै नमः ॐ शशाङ्कशेखरप्राणवल्लभायै नमः ॐ सदा पञ्चदशात्मैक्यस्वरूपायै नमः ॐ वज्रमाणिक्यकनकिरीटायै नमः ॐ कस्तूरीतिलकोल्लासिनिटलायै नमः ॐ भस्मरेखकाङ्कितलसन्मकुटायै नमः ॐ विकचाम्बोरुहदळललोचनायै नमः ॐ सरच्चाम्पेयपुष्पाभनासिकायै नमः ॐ लसत्काञ्चनताटङ्कयुगलायै नमः ॐ मणिदर्पणसम्कासकपोलायै नमः ॐ ताम्बूलपोरितस्मेरवदनाय नमः ॐ सुपक्वदाडिमीबीजरदनायै नमः ॐ म्बुपोगसमक्षाय कन्दरायै नमः ॐ स्थूलमुक्ताफलोदारसुहारायै नमः ॐ गिरीशबद्धमाङ्गल्यमङ्गलायै नमः ॐ पद्मपासाङ्कुशलसत्कराब्जायै नमः ॐ पद्मकैरवमन्दारसुमालिन्ये नमः ॐ सुवर्णकुम्भयुग्माभसुकुचायै नमः ॐ रमणीयचतुर्बाहुसंयुक्ताय नमः ॐ कनकाङ्गदकेयूरभूषितायै नमः ॐ बृहत्सौवर्णसौन्दर्यवसनाय नमः ॐ बृहन्नितम्बविलसज्जघनायै नमः ॐ सौभाग्यजातशृङ्गारमध्यमायै नमः ॐ दिव्यभूषणसन्दोहरञ्जितायै नमः ॐ पारिजातगुणाधिक्यपदाब्जायै नमः ॐ सुपद्मरागसङ्कासचरणाय नमः ॐ कामकोटिमहापद्मपीठस्थायै नमः ॐ श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमः ॐ सचामरमावाणीविराजितायै नमः ॐ भक्तरक्षणदाक्षिण्यकटाक्षायै नमः ॐ ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमः ॐ मरवधू सेविताये नमः ॐ लीलाकल्पितब्रह्माण्डमण्डलाय नमः ॐ अमृतादिमहाशक्तिसंवृतायै नमः ॐ एकातप्रतसाम्राज्यदायिकायै नमः ॐ सनकादिसमाराध्यपादुकाय नमः ॐ देवर्षिस्तूयमानवैभवायै नमः ॐ कलसोद्भवदूर्वासपूजितायै नमः ॐ भवक्त्र षड्भक्त्रवत्सलायै नमः ॐ चक्रराजमहामन्त्रमध्यवर्चे नमः ॐ चिदग्निकुण्डसम्भूतसुदेहायै नमः ॐ सशाङ्कखण्डसंयुक्तमकुटायै नमः ॐ मत्तहंसवधू नमः ॐ वन्दारुजनसन्दोहवन्दितायै नमः ॐ अन्तर्मुखजनानन्दफलदायी नमः ॐ पतिव्रताङ्गनाभीष्टफलदायी नमः ॐ अव्याजकरुणापूरपूरितायै नमः ॐ नितान्तसच्चिदानन्दसंयुक्तायै नमः ॐ सहस्रसूर्यसंयुक्तप्रकाशायै नमः ॐ रत्नचिन्तामणिगृहमध्यस्थायै नमः ॐ हानिवृद्धिगुणाधिक्यरहिताये नमः ॐ महापद्माटवीमध्यनिवासाय नमः ॐ जाग्रत्स्वप्नसुक्षिप्तीनां साक्षीभूत्यै नमः ॐ महापापौघपानां विनाशिन्ये नमः ॐ दुष्टभीतिमहाभीतिभञ्जनायै नमः ॐ समस्तदेवदनुजप्रेरकायै नमः ॐ समस्तहृदयाम्भोजनिलयायै नमः ॐ अनाहतमहापद्ममन्दिराय नमः ॐ सहस्रार सरोजातवासिताये नमः ॐ पुनरावृत्तिरहितपुरस्ताय नमः ॐ वाणी गायत्री सावित्री सन्नुताये नमः ॐ रमाभूमिसुताराध्यपदाब्जायै नमः ॐ लोपामुद्राचितश्रीमच्छरणाय नमः ॐ सहस्ररतिसौन्दर्यशरीराय नमः ॐ भावनामात्रसन्तुष्टहृदयाय नमः ॐ सत्यसम्पूर्णविज्ञानसिद्धिदायै नमः ॐ श्रीलोचनकृतोल्लासफलदायै नमः ॐ श्रीसुधाब्धिमणिद्वीपमध्यगायै नमः ॐ दक्षाध्वरविनिद्भेदसाधनाय नमः ॐ श्रीनाथसोदरीभूतशोभितायै नमः ॐ चन्द्रशेखरभक्तातिभञ्जनाय नमः ॐ सर्वोपाविनिर्मुक्तचैतन्यायै नमः ॐ नामपारायणाभीष्टफलदायै नमः ॐ सृष्टिस्थितितिरोधानसङ्कल्पायै नमः ॐ श्रीषोडसाक्षरीमन्त्रमध्यगाय नमः ॐ अनाद्यन्तस्वयंभूतदिव्यमूर्त्ये नमः ॐ भक्तहंसपर्यामुख्यवियोगायै नमः ॐ मातृमण्डलसंयुक्तललितायै नमः ॐ भण्डदैत्यमहासत्त्वनासनाय नमः ॐ क्रूरभण्डशिरच्छेदनिपुणाय नमः ॐ धात्राक्षितसुराधीसुखदायै नमः ॐ चण्डमुण्डनिशुम्भादिखण्डनाय नमः ॐ रक्ताक्षरक्तजिह्वादिशिक्षणायै नमः ॐ महिषासुरदौर्वीर्यनिग्रहायै नमः ॐ अभ्रकेशमहोत्साहकारणाय नमः ॐ महेशयुक्तनटनातत्पराय नमः ॐ निजभर्तृमुखाम्बोजचिन्तनाय नमः ॐ वृषभध्वजविज्ञानभावनाय नमः ॐ जन्ममृत्युजरारोगभञ्जनाय नमः ॐ विधेयमुक्तविज्ञानसिद्धिदायै नमः ॐ कामक्रोधादिषड्वर्गनासनाय नमः ॐ राजराजाचितपदसरोजायै नमः ॐ सर्ववेदान्तसंसिद्धसुतत्त्वाय नमः ॐ श्रीवीरभक्तविज्ञाननिधानाय नमः ॐ अशेषदुष्टधनुजसूदनाय नमः ॐ साक्षात्रीदक्षिणामूर्तिमनोज्ञायै नमः ॐ हयमेदाग्रसम्पूज्यमहिमायै नमः ॐ दक्षप्रजापतिसुतावेषाढ्यायै नमः ॐ सुमभाणेक्षु कोदण्डमण्डितायै नमः ॐ नित्ययौवनमाङ्गल्यमङ्गलायै नमः ॐ महादेवसमायुक्तलीलायै नमः ඕෝම් මහා දේවර තෞත්සුක්්‍ය මහා දේවයේ නමහා ශ්‍රී ලලිතා අස්ත්‍රෝතර සතනාමාවලි සම්පූර්ණම්. ඔවුම් ශ්‍රීමාත්‍රයනමහා ඔවුන් නවස්සෙවාය.